श्री रुद्रचण्डी स्तोत्रम्। ध्यानम्। रक्तवर्णां महादेवी लसच्चन्द्रविभूषितां पट्टवस्त्रपरिधानां स्वर्णालङ्कारभूषितं वराभयकरां देवीं मुण्डमालाविभूषितां कोटिचन्द्रसमासीनां वदनैशोभितां परं करालवदनां देवीं किञ्चिजिह्वाञ्च लोलितां स्वर्णवर्णमहादेव हृदयोपरि संस्थिताम् अक्षमालाधरां देवीं जपकर्मसमाहितां वाञ्छितार्थप्रदायिनीं रुद्रचण्डीमहं भजे। श्रीशङ्कर उवाच। चण्डिका हृदयं यस्य शरणं यः करोत्यपि अनन्तफलमाप्नोति देवी चण्डी प्रसादतः। घोरचण्डी महाचण्डी चण्डमुण्डविखण्डिनी चतुर्वक्त्रा महावीर्या महादेवविभूषिता रक्तदन्ता वरारोहा महिषासुरमर्दिनी तारिणी जननी दुर्गा चण्डिका चण्डविक्रमा गुह्यकाली जगद्धात्री चण्डी च यामलोद्भवा श्मशानवासिनी देवी घोरचण्डी भयानका शिवा घोरा रुद्रचण्डी महेशी गणभूषिता जाह्नवी परमा कृष्णा महात्रिपुरसुन्दरी श्रीविद्या परमा विद्या चण्डिका वैरिमर्दिनी दुर्गा दुर्गशिवा घोरा चण्डहस्ता प्रचण्डिका महेशी बगला देवी भैरवी चण्डविक्रमा प्रमर्थैर्भूषिता कृष्णा चामुण्डा मुण्डमर्दिनी रणखण्डा चन्द्रघण्टा रणे रामवरप्रदा मारणी भद्रकाली च शिवा घोरभयानका विष्णुप्रिया महामाया नन्दगोपगृहोद्भवा मङ्गला जननी चण्डी महाक्रुद्धा भयङ्करी विमला भैरवी निद्रा जातिरूपा मनोहरा तृष्णा निद्रा क्षुधा माया शक्तिर्माया मनोहरा तस्मै देव्यै नमो या वै सर्वरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इमां चण्डी जगद्धात्रीं ब्राह्मणस्तु सदा पठेत् नान्यस्तु सम्पठेत् देवी पठने ब्रह्मः भवेत् यः शृणोति धरायां च मुच्यते सर्वपातकै ब्रह्महत्या च गोहत्या स्त्रीवधोद्भवपातकम् श्वश्रूगमनपापं च कन्यागमनपातकं तत्सर्वं पातकं दुर्गे मातुर्गमनपातकं सुतस्त्रीगमनं चैव यद्यप्तापं प्रजायते परदारकृतं पापं तत्क्षणादेव नश्यति जन्म जन्मान्तरत्पादपात् गुरुहत्यादिपातकात् मुच्यते देवे गुरुपत्नी सुसङ्गतां मनसा वचसा पापं यत्पापं ब्रह्महिंसने मिथ्याजन्यं च यत्पापं तत्पापं नश्यति क्षणात् श्रवणं पठनं चैव यः करोति धरातले सदन्यश्च कृतार्थश्च राजा राजाधिपो भवेत् रविवारे यदा चण्डी पठेदा गमसम्मतां नवावृत्तिफलं तस्य जायते नात्र संशयः सोमवारे यदा चण्डी पठेद्यस्तु समाहितः सहस्रावृत्तिपाठस्य फलं जनीः सुव्रता कुजवारे जगद्धात्रीं पठेदागमसम्मतां शतावृत्तिफलं तस्य बुधे लक्षफलं ध्रुवम् गुरौ यदि महामाये लक्षयुग्मफलं ध्रुवं शुक्रे देवी जगद्धात्री चण्डीपाठेन शाङ्करी ज्ञेयं तुल्यफलं दुर्गे यदि चण्डी समाहितः शनिवारे जगद्धात्री कोट्यावृत्तिफलं ध्रुवम् अत एव महेशानी यो वै चण्डी समभ्यसेत् सा सद्यश्च कृतार्था स्याद्राजराजादिपो भवेत् आरोग्यं विजयं सौख्यं वस्त्ररत्नप्रवालकं पठनाच्छ्रवणाच्छैव जायते नात्र संशयः धनं धान्यं प्रवालं च वस्त्रं रत्नविभूषणं चण्डीश्रवणमात्रेण कुर्यात् सर्वं महेश्वरी
यः करिष्यत्वविज्ञाय रुद्राय मलचण्डिकां पापैरेत्यै समायुक्तो रौरवं नरकं व्रजेत् अश्रद्धया च कुर्वन्ति ते च पातकिनो नरा रौरवं नरकं कुण्डं कृमिकुण्डं मलस्य वै शुक्रस्य कुण्डं स्त्रीकुण्डं यान्ति ते ह्यचिरेण वै ततः पितृगणैर्सार्धं विष्टायां जायते कृमि शृणु देवी महामाये चण्डीपाठं करोति य गङ्गायां चैव यत्पुण्यं काश्यां विश्वेश्वराग्रतः प्रयागे मुण्डने चैव हरिद्वारे हरे गृहे तस्य पुण्यं भवेद्देवी सत्यं दुर्गे रमे शिवे त्रिगयायां त्रिकाश्यां वै यच्छ पुण्यं समुत्थितं तच्च पुण्यं तच्च पुण्यं तच्च पुण्यं न संशयः अन्यच्च भवानी च भवानी चोच्यते बुधै भकारस्तु भकारः केवलं शिवः वाणी चैव जगद्धात्री वरारोहे भकारकः प्रेतवद्देवि विश्वेशी भकारः प्रेतवत्सदा आरोग्यं च जयं पुण्यं नातः सुखविवर्धनं धनं पुत्रजरारोग्यं कुष्ठं गलितनाशनम् अर्धाङ्गरोगान्मुच्येत दद्रुरोगाच्च पार्वती सत्यं सत्यं जगद्धात्री महामाये शिवे शिवे चण्डे चण्डि महारावे चण्डिकाव्याधिनाशिनी मन्दे दिने महेशानि विशेषफलदायिनी सर्वदुःखादिमुच्यते भक्त्या चण्डी शृणोति य ब्राह्मणो हितकारी च पठेन्नियतमानसः मङ्गलं मङ्गलं ज्ञेयं मङ्गलं जयमङ्गलं भवेद्धिपुत्रपौत्रश्च कन्यादासादिभिर्युतः तत्त्वज्ञानेन निधनकाले निर्वाणमाप्नुयात् मणिदानोद्भवं पुण्यं तुलाहिरण्यके तथा चण्डीश्रवणमात्रेण पठनात् ब्राह्मणोऽपि च निर्वाणमेति देवेशी महास्त्वस्त्ययने हितः सर्वत्र विजयं याति श्रवणाद्गृहदोषतः मुच्यते च जगद्धात्री राजराजाधिपो भवेत् महाचण्डी शिवा घोरा महाभीमा भयानका काञ्चनी कमला विद्या महारोगविमर्दिनी गुह्यचण्डी घोरचण्डी चण्डी त्रैलोक्यदुर्लभा देवानां दुर्लभा चण्डी रुद्रायमलसम्मता अप्रकाश्या महादेवी प्रिया रावणमर्दिनी मत्स्यप्रिया मांसरता मत्स्यमांसबलिप्रिया मदमत्ता महानित्या भूतप्रमथसङ्गता महाभागा महारामा धान्यदा धनरत्नदा वस्त्रदा मणिराज्यादि सदा विषयवर्धिनी मुक्तिदा सर्वदा चण्डी महापत्तिविनाशिनी इमां हि चण्डीं पठते मनुष्यः शृणोति भक्त्या परमां शिवस्य चण्डीं धरण्यामतिपुण्ययुक्तां स वै न गच्छेत् परमन्दिरं किल जप्यं मनोरथं दुर्गे तनोति धरणीतले रुद्रचण्डी प्रसादेन किं न सिद्ध्यति भूतले अन्यच्च रुद्रध्येया रुद्ररूपा रुद्राणी रुद्रवल्लभा रुद्रशक्ति रुद्ररूपा रुद्राननसमन्विता शिवचण्डी महाचण्डी शिवप्रेतगणान्विता भैरवी परमा विद्या महाविद्या च षोडशी सुन्दरी परमा पूज्या महात्रिपुरसुन्दरी गुह्यकाली भद्रकाली महाकालविमर्दिनी कृष्णा तृष्णा स्वरूपा सा जगन्मोहनकारिणी अतिमात्रा महालज्जा सर्वमङ्गलदायिनी घोरतन्द्री भीमरूपा भीमादेवी मनोहरा मङ्गला बगला सिद्धिदायिनी सर्वदा शिवा स्मृतिरूपा कीर्तिरूपा योगीन्द्रैरपि सेविता भयानका महादेवी भयदुःखविनाशिनी चण्डिका शक्तिहस्ता च कौमारी सर्वकामदा वाराही च वराहास्या इन्द्राणी शक्रपूजिता माहेश्वरी महेशस्य महेशगणभूषिता चामुण्डा नारसिंही च नृसिंहपुरमर्दिनी
सर्वशत्रुप्रशमनी सर्वारोग्यप्रदायिनी इति सत्यं महादेवी सत्यं सत्यं वदाम्यहम्। नैव शोको नैव रोगो नैव दुःखं भयं तथा आरोग्यं मङ्गलं नित्यं करोति शुभमङ्गलं। महेशाणि वनारोहे ब्रवीमि सदिदं वचः अभक्ताय न दातव्यं मम प्राणादिकं शुभं तव भक्त्या प्रशान्ताय शिवविष्णुप्रियाय च दद्यात् कदाचित् देवेशी सत्यं सत्यं महेश्वरी अनन्तफलमाप्नोति शिवचण्डी प्रसादतः। अश्वमेधं वाजपेयं राजसूयशतानि च तुष्टाश्च पितरो देवास्तथा च सर्वदेवता। दुर्गेयं मृण्मयी ज्ञानं रुद्रायामलपुस्तकं मन्त्रमक्षरसंज्ञानं करोत्यपि नराधमा। अत एव महेशानि किं वक्षे तव सन्निधौ लम्बोदरादिकश्चण्डी पठनाच्छ्रवणात् यः तत्त्वमस्यादिवाक्येन मुक्तिमाप्नोति दुर्लभाम्। इति श्री रुद्रायमले देवीश्वरसंवादे श्री रुद्रचण्डी स्तोत्रम्।